ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे वयं यद्यत् पठितवन्तः तद् एकवारं स्मरामः। सर्वसमासान्तप्रकरणे वयं भवामः। तस्मिंश्च प्रकरणे गतपाठः द्वितीयः पाठः प्रवृत्तः। तत्र ऋक्पूरब्धूः पथामानक्षे इति सूत्रं वयं पठन्तः स्मः। अस्य सूत्रस्य पठनपरतया तत्र अस्माभिः द्व्यन्तरूपसर्गेभ्योपईत् इति एकं सूत्रं पठितम्। तत्र ईत् विधानम् अपशब्दस्य यः अकारः वर्तते तस्य एतेन सूत्रेण कृतम्। तत्र अस्माभिः अन्तरीपं, द्वीपम्, अन्तरीपं, प्रदीपं, समीपम् इत्यादीनि उदाहरणानि दृष्टानि। तत्र एकं वार्तिकमपि पठितम्, अवर्णान्ताद्वा इति। नाम अवर्णान्ताद् उपसर्गात् परस्य अप इत्यस्य अ इति आदेशः विकल्पेन कर्तव्यः इति तत्र पठितं। ततः ऊदनोर्देशे इति सूत्रमपि अस्माभिः पठितं। तत्र ईत् इति विधानस्य अपवादः भवति अयम्, अथवा इदं सूत्रम् अपवादः भवति ऊदनोर्देशे। तेन अप इत्यस्य अकारस्य स्थाने यदा यदा अनु इत्यस्मात् परः यदा भवति अप इति, तस्य अकारस्य ऊकारादेशः भवति, यथा अनूपः इति प्रयोगः सिद्ध्यति। ततः परं ऋक्पूरब्धूः पथामानक्षे इत्यस्मिन् सूत्रे पठितः यः धुर्शब्दः, तं धुरशब्दमादाय अस्माभिः विचारः कृतः। तस्य उदाहरणं तत्सम्बन्धी तत्र निषेधः उक्तः अनक्षे इति। अनक्षे इति इत्यस्य अर्थः अक्षसम्बन्धी या धूः तदन्तात् अकार प्रत्ययो न इति यत् पठितं तदपि अस्माभिः अत्र विस्तरेण ज्ञातम्। इदानीं तस्मिन्नेव सूत्रे, नाम ऋक्पूरब्धूः पथामानक्षे इत्यस्मिन् सूत्रे अन्तिमः शब्दः यः वर्तते पथिन् इति, तमन्तिमं शब्दम् आदाय वयम् अग्रे पठामः। व्याख्यातारम् अनुसरन्तु किं कथयति। अथ पथिन् शब्दस्य उदाहरति, नाम पथिन् शब्दस्य समासान्तः यः वर्तते अप्रत्ययः, तस्य उदाहरणं ददाति इत्यर्थः। किं कथयति, सखीपथाविति सखीपथाविति न वक्तव्यं, सखीपथेति इति वक्तव्यं। सखीपथौ इति उदाहरणं न निर्मितम् अस्ति मूले, सखीपथः इति उदाहरणं निर्मितं वर्तते, परन्तु तत्र सखीपथौ इत्यस्य रूपसिद्धिः सखीपथौ इति इत्यपि वक्तुं शक्नोति व्याख्याता। कुतः? तेन सखीपथौ इति प्रयोगं मत्वा तत्र पाठः कृतः वर्तते। अथवा कदाचित् अस्य सविधे या मूलकृतिः स्यात् कौमुद्याः, तत्र सखीपथौ इति उदाहरणं लिखितं स्यात्, ज्ञास्यते। सखीपथः इत्यपि प्रयोगं साधयिष्यति। सखीपथौ इति आदौ कथयन् अस्ति इति। किं कथयति, सखा च पन्थाश्च इति द्वन्द्वसमासः प्रकृते वर्तते इति कथयन् अस्ति। तर्हि सखा च पन्थाश्च इति द्वन्द्वे
समासान्तः अकारप्रत्ययः इति तु लौकिकविग्रहः। सखा च पन्थाश्च। अलौकिकविग्रहः सखिन् सखि सु पथिन् सु। समासः प्रातिपदिकसंज्ञा सुलुक् सखि पथिन्। सखि पथिन् इत्यवस्थायां तत्र अकारप्रत्ययः भवति। सखिपथिन् अ। तर्हि न वर्णः यः वर्तते अकारे परतः अग्रे कथयति नस्तद्धिते। नान्तस्य पदस्य टेर् लोपः स्यात् तद्धिते परे। अत्र सखिपथिन् इति नान्तं लब्धमेव वर्तते, अतः तस्य इन् इति यः टिभागः वर्तते तस्य लोपः भवति। किमवशिष्यते? सखिपथ् अ। द्वन्द्वः खलु आश्रितः, इतरेतरयोगद्वन्द्वः आश्रितः इति कृत्वा औ प्रत्ययः वृद्धिः सखिपथौ इति प्रयोगः सिद्ध्यति। समीचीनं। ततः तत्र अग्रे कथयति सखिपथ इति पाठेतु। इदानीं पाठभेदं दर्शयति। नाम यदि मूले सखिपथः इति पाठः वर्तते तदा तु सख्युः पन्थाः इति तत्पुरुषः। नाम एषः मूले सखिपथौ इति पाठम् अङ्गीकरोति। अतः सखिपथौ इति द्वन्द्वस्थम् उदाहरणमादाय तत्र उदाहृतवान्। सखिपथः इति अस्माकं पुरतः विद्यते पाठः अत्र, अतः तद्विषये तत्र समासान्तरं कथयति। सख्युः पन्थाः सखिपथः इति तत्र समासान्तः अच् प्रत्ययः भवति। सखिपथः इति प्रयोगः सिद्धः भवति। अन्यदुदाहरणं ददाति रम्यपथो देशः इति। रम्यः पन्थाः यस्य। बहुव्रीहिसमासः वर्तते अत्रापि। अतः अत्रापि रम्यपथिन् इति लभ्यते समासविधानानन्तरं। ततः ऋक्पूरब्धुः इत्यनेन अप्रत्ययः टिलोपः सखि रम्यपथ सुसस्यऋत्वविसर्गे रम्यपथः इति प्रयोगः भवति सिद्धः। समीचीनम्। अग्रे कथयति अच् प्रत्यन्ववपूर्वात् सामलोम्नः इति सूत्रम्। अस्तु, एतत् सूत्रं पठिष्यामः। एतावता तर्हि अस्माभिः इदानीं ऋक्पूरब्धुः पथामानक्षे इति सूत्रस्थः विचारः सर्वोऽपि कृतः। अत्र उदाहरणानां साधनाय सूत्राणाम् अपेक्षा द्वित्राणाम् आपतिता। सा च अपेक्षा, तां च अपेक्षां पुरस्कृत्य प्रकृते ग्रन्थकारेण इदं सूत्रं पूर्णतया एतावता व्याख्यातं वर्तते। इदानीं समासान्त अच् प्रत्ययविधायकं सूत्रम् अस्माभिः अग्रे पठिष्यते। तत्सूत्रं भवति इत्थम्। अच् प्रत्यन्ववपूर्वात् सामलोम्नः इति। अस्मिन् सूत्रे तत्र पदविभागमादौ पश्यामः। अच् इति प्रथमाविभक्तेः एकवचनं भवति। प्रत्यन्ववपूर्वात् इति द्वितीयं पदं भवति। प्रत्यन्ववपूर्वात् इत्यस्मिन् पदे पञ्चमी विभक्तिः भवति, एकवचनं च इदं भवति। सामलोम्नः। सामलोम्नः इत्यत्र अपि पञ्चमी विभक्तिः भवति, एकवचनं च भवति। समीचीनम्। आम्, तर्हि अत्र विग्रहः अस्ति अस्माभिः ज्ञातव्यः। कः विग्रहः अस्ति उच्यमानः इति चेत् प्रत्यन्ववपूर्वात् तत्र विग्रहः इत्थं। प्रतिश्च अनुश्च अवश्च
प्रत्यन्ववम् प्रत्यन्वव प्रत्यन्ववं पूर्वं यस्य तत् प्रत्यन्ववपूर्वं तस्मात् प्रत्यन्ववपूर्वात् अत्र समाहारद्वन्द्वगर्भबहुव्रीहिः वर्तते। नाम अन्तः अस्य समाहारः वर्तते, बहिः अत्र बहुव्रीहिः वर्तते इति। नाम बहुव्रीहेः अन्तः समाहारद्वन्द्वः वर्तते इति भवतु। सामलोम्नः साम च लोम च। साम इति नपुंसकलिङ्गे विद्यमानः नकारान्तः शब्दः यः तस्य रूपं, लोम इति अपि तद्वदेव अत्रापि लोमन् इति नपुंसकलिङ्गे भवति प्रातिपदिकं, तस्य प्रथमाविभक्तेः एकवचनम्। अतः साम च लोम च सामलोम तस्मात् सामलोम्नः। अत्र अपि समाहारद्वन्द्वः आश्रितः वर्तते। समाहारद्वन्द्वस्य पञ्चमीविभक्तेः एकवचनं वर्तते इति। सामलोम्नः इति पदस्य प्रत्यन्ववपूर्वात् इति पदं विशेषणपदं भवति। नाम साम अपि च सामन् लोमन् इति अन्ते वर्तते यस्य शब्दस्य तस्मात् अच् प्रत्ययः भवति, यस्य समासशब्दस्य इत्यर्थः। तस्मात् अच् इति प्रत्ययः भवति, परन्तु यदि तस्मात् पूर्वं प्रति वा अनु वा अव वा एते यदि भवन्ति। अस्तु, सूत्रार्थे इतोपि अस्माकं विषयः स्फुटः भविष्यति। व्याख्यातारम् अनुसरामः। किं कथयति? एतत्पूर्वादिति, अर्थात् मूले सूत्रार्थः यः कृतः सः द्रष्टव्यः इत्यर्थः। मूले किमुक्तम्? एतत्पूर्वात् सामलोमान्तात् समासात् अच् स्यात्। एतत्पूर्वात् नाम अच् प्रत्यन्ववपूर्वात् इति। तद् व्याख्याता अपि कथयन्नस्ति, पश्यन्तु। प्रति अनु अव एतत्पूर्वकात् इत्यर्थः। नाम एते त्रयः यदा पूर्वं भवन्ति तदा। कस्मात्? सामन् इति शब्दात् अथवा लोमन् इति शब्दात्। अतः मूले उक्तम् एतत्पूर्वात् सामलोमान्तात् समासात् अच् प्रत्ययः स्यात् इति। समीचीनं। तत्र अयमर्थः समासान्ताः तद्धिताः ज्ञाप्रातिपदिकात् तु नानुवर्तते, प्रातिपदिकात् ज्ञाप्रातिपदिकात् अपि वक्तुं शक्यते। प्रत्ययः परश्च एताः अनुवृत्तयः आगताः, ततः परम् एवं रीत्या सूत्रार्थः फलति। अधिकाराः अनुवृत्तयश्च अत्र वर्तन्ते इति। पञ्चमाध्यायस्य चतुर्थपादस्य समासान्ताः इत्यस्य प्रकरणस्य इदं सूत्रं पञ्चसप्ततितमं सूत्रं भवतु। आम्, तर्हि प्रकृते उदाह्रियते किं? प्रतिसाम इति। प्रतिसाम इत्यस्य विग्रहः कथम् इति चेत् प्रतिगतं साम इति विग्रहः अस्ति क्रियमाणः। नाम इति व्याख्यात्र अलौकिकविग्रहः दर्श्यमानः वर्तते। अतः अत्र वस्तुतः समासानां विधानम् अस्माभिः प्रसङ्गं, सन्दर्भं, प्रयोगं च दृष्ट्वा कर्तुं शक्यते। प्रतिसामम् इत्यत्र अव्ययीभावोऽपि भवितुमर्हति, अथवा प्रादिसमासः अपि अस्माभिः कर्तुं शक्यते। अव्ययीभावः कर्तव्यश्चेत् तत्र विद्यमानाः ये अर्थाः उक्ताः विभक्त्यादयः, तत्र तेषु अर्थेषु कञ्चन अर्थं स्वीकृत्य अनुकूलं
तत्र वयम् अव्ययीभावमपि कर्तुं शक्नुमः। प्रादिसमासः अपि अत्र कुगतिप्रादयः इत्यनेन कर्तुं शक्यते। अतः समासे सति ततः सुब्लुक् भवति। प्रतिगतं साम इत्यत्र तु व्याख्यात्रा तु तत्र प्रादिसमासः आश्रितः वर्तते। अतः प्रकृते अलौकिकविग्रहः भवति प्रति साम इति। यथा तत्र भवन्तः स्मरेयुः इति अस्माभिः एतादृशाः प्रयोगाः पूर्वमपि पठिताः वर्तन्ते। प्रगतः आचार्यः प्राचार्यः इत्यादिवत्। तत्र प्रादिभ्यो धातुजस्य वाच्यो वाचोत्तरपदलोपः इति तस्य एव अर्थविस्तारे अस्माभिः इदं वार्तिकं पठितमासीत्। तत्रैव विद्यमानेन केनचन वार्तिकेन अत्र यदि गतम् इति उत्तरपदलोपः अपि अपेक्षितः तर्हि तत्र प्रादिभ्यो वाच्यः वाचोत्तरपदलोपः इति तु बहुव्रीहिविषयः। तत्र प्रादयः गताद्यर्थे प्रथमया इत्यनेन तत्र प्राचार्यः इत्यादिषु अस्माभिः समासः पठितः आसीत्। अतः तेषु एव प्रादिप्रपञ्चे विद्यमानेषु समासविधानेषु कञ्चन समासविधानमादाय वयं समासम् अत्र वक्तुं शक्नुमः। भवतु नाम तर्हि प्रकृते प्रतिगतं साम इत्यत्र अलौकिकविग्रहः प्रति सामन् प्रति सामन् सु ततः समासः प्रातिपदिकसंज्ञा सुब्लुक् प्रति सामन् इति आयाति। ततः अच् प्रत्ययः केन अच् प्रत्यन्वव पूर्वसामलोम्नः। यतः प्रति इति पूर्वं वर्तते साम इत्यस्मात् अतः प्रतिपूर्वं वर्तते साम इति कृत्वा अच् प्रत्ययः भवति। अतः प्रति सामन् नस्तद्धिते इति टिलोपः कथयति अग्रे। अतः अन् इत्येतस्य लोपः भवति। अतः प्रतिसाम मेलनेन प्रतिसाम सु सस्य सुस्थाने पूर्वरूपादिकं कृत्वा प्रतिसाम इति। यदि तु अव्ययीभावः तर्हि तु तत्र नाव्ययीभावादतों तु पञ्चम्याः इत्यादयः विषयाः उपस्थिताः भवन्ति। समीचीनम्। अग्रे अनुसामम् इति। अत्र पश्यन्तु, अनुगतं साम इति विग्रहः प्रदर्शितः। प्रकृतेपि प्रादिसमासः कथयितुं शक्यते। अतः अत्रापि लौकिकः विग्रहः अलौकिकः विग्रहः समासः प्रातिपदिकसंज्ञा सुब्लुक् अनुसामन् इति अवशिष्यते। अस्याम् अवस्थायाम् अच् प्रत्यन्वव पूर्वात् सामलोम्नः इत्यनेन अच् प्रत्ययः अनुसामन् पूर्ववत् तिलोपः कथयन्नस्ति अग्रे व्याख्याता अपि अनुसाम ततः सु पूर्वरूपादिकं कृत्वा अनुसामम् इति प्रयोगः सिद्ध्यति। ततः प्रतिपूर्वस्य उदाहरणं दृष्टम् अनुपूर्वस्य उदाहरणं दृष्टम्। इदानीम् अवपूर्वस्य सामन् शब्दस्य उदाहरणं वयं पश्यामः। अच् प्रत्ययार्थम् अवसाम इति अवकृष्टं साम इति विग्रहः। अत्रापि प्रादिसमासः वक्तुं शक्यते। अतः तत्र पूर्ववदेव प्रक्रिया समासः प्रातिपदिकसंज्ञा सुब्लुक् अवसामन् इत्यवस्थायाम् अच् टिलोपः सु पूर्वरूपम् अवसामम् इति प्रयोगः सिद्ध्यति। एवमेव तत्र एतावता सामन् नाम प्रति
अनु अव एतेभ्यः परस्मात् सामन् इति शब्दात् अच् प्रत्ययस्य उदाहरणानि पठितानि। अपरः अपि शब्दः तत्र उक्तः वर्तते खलु मूले, कः सः इति चेत् लोमन् इति, तस्यापि उदाहरणानि अग्रे उक्तानि वर्तन्ते। पठितानाम् उदाहरणानाम् अर्थविषये अपि किञ्चित् अस्माभिः ज्ञातव्यं। प्रतिसामम् अर्थात् यत् सम्यक्तया नोच्चारितं साममन्त्राः सम्यक्तया न उच्चारिताः, नाम गायनं न कृतं, सामान्येन एव तत्र तेषां साममन्त्राणाम् उच्चारणं कृतम् इति। ततः अनुसामं प्रकृते तादृशः अर्थः न, प्रकृते तु सौहार्दपूर्वकम् उच्चारितं यत् साम तत्। अवसामं नाम तत्र सौजन्यं न प्रकटितं तस्य उच्चारणे, किञ्चित् तत्र अवमाननापूर्वकं साम्नः उच्चारणं कृतं केनचन वेदविरोधिना अथवा साम्नि अश्रद्धावता भवतु। एवं तर्हि तत्र अस्यापि उदाहरणानि भवन्ति। यथा अवगतं लोम इति विग्रहः, अवलोमम् इति सिद्ध्यति। एवमेव अन्यदुदाहरणं मूले दत्तं प्रतिलोम, प्रतिगतं लोम यस्य इति विग्रहः क्रमेण यदि द्रष्टव्यं तत्र आदौ किमुक्तम् प्रतिलोमम्, अनुलोमम्, अवलोमम् इति। अवलोमं तु व्याख्यात्र अन्तिमम् एकमेव उदाहरणं स्वीकृतं। मूले तु सर्वेपि तत्र त्रीणि अपि उदाहरणानि सर्वाणि अपि उदाहृतानि। तर्हि प्रतिलोमं, प्रतिगतं लोम यस्य इति विग्रहः, एवं खलु विपरीतम् इति अर्थः भवति प्रतिलोमम् इत्यस्य। अपि च अवलोमम् इति, एवं खलु अवलोमं नाम येन क्रमः अवगतः ज्ञातः, सः तस्य तदर्थम् उच्यते। अवलोम, अवगतं लोम अवलोम इति वक्तुं शक्यते। ततः अनुलोम इत्यस्य एकं त्यक्तं खलु मध्ये। अनुलोम इत्यस्य यथाक्रमम् यथाक्रमं तत्र ये पदार्थाः अस्माकं पुरतः भवन्ति तेषां कृते वदामः एते अनुलोमक्रमेण वर्तन्ते, नाम विपरीतक्रमेण न वर्तन्ते। अतः क्रमम् अनतिक्रम्य एतादृशः अर्थः अत्र अनुलोमम् इत्यस्य भवितुम् अर्हति। प्रतिलोमम् इत्यस्य अर्थः अनुलोमम् इत्यस्मात् भिन्नः अर्थः। अवलोमम् इति तु नाम तत्र अवगतं लोम इति, नाम ज्ञातक्रमत्वम् इत्यर्थः। अतः इमानि यानि उदाहरणानि सन्ति तेषां रूपसिद्धिः एतेन सूत्रेण अच् प्रत्यन् ववपूर्वात् सामलोमनः इत्यनेन अच् प्रत्ययविधानद्वारा सिद्धा भवति इति एतावान् विशेषः एतेषु उदाहरणेषु वर्तते। अग्रे अत्र वार्तिकं किञ्चन अस्ति उच्यमानं। तद्वार्तिकं कथमस्ति चेत् कृष्णोदक्पाण्डुसङ्ख्या पूर्वाया भूमेरजिष्यते इति। अस्य वार्तिकस्य पदच्छेदः द्रष्टव्यः। यद्यपि मूले वार्तिकत्वेन पाठः दृश्यमानः वर्तते, एषः तु व्याख्याता किमपि अन्यदेव कथयिष्यति, तद्वयं पश्चात् द्रक्ष्यामः। आदौ तत्र वार्तिकस्य पदच्छेदः, वार्तिकस्य अर्थं च पश्यामः। वार्तिकस्य पदच्छेदः कथमिति चेत् अत्र कृष्णोदकपाण्डुसङ्ख्या पूर्वायाः इति एकं पदं वर्तते, पञ्चमीविभक्तेः एकवचनं भवति।
भूमेः इत्यपि पञ्चमी विभक्तेः एकवचनं भवति। अच् इति प्रथमान्तं भवति। इष्यते इति इषु इच्छायाम् इति क्रियापदस्य तत्र लट् लकारे प्रथमपुरुषे एकवचनं भवति। समीचीनं। कर्मणि सह प्रयोगः इष्यते। कः इष्यते? अच् इष्यते। कैः इष्यते? तत्र शास्त्रविधानकर्तृभिः इष्यते भवतु नाम। एवं तर्हि विग्रहं पश्यन्तु। कृष्णश्च अथवा कृष्णश्च उदक् च पाण्डुश्च कृष्णोदक पाण्डवः पाण्डुश्च संख्या च इत्यपि तत्र अस्ति। पाण्डुश्च संख्या च कृष्णोदकपाण्डुसंख्याः कृष्णोदकपाण्डुसंख्याः पूर्वं वर्तन्ते ये यस्याः सा कृष्णोदकपाण्डुसंख्या पूर्वा तस्याः कृष्णोदकपाण्डुसंख्या पूर्वायाः इति। एवं खलु? का सा कृष्णोदकपाण्डुसंख्या पूर्वा अत्र इति चेत् भूमिः। अतः भूमेः इत्यस्य विशेषणं भवति कृष्णोदकपाण्डुसंख्या पूर्वायाः इति पदं। यथा सूत्रे पूर्वात् सामलोम्नः इति पदस्य सामलोम्नः इति पदस्य प्रत्यन्ववपूर्वात् इति पदं विशेषणपदं भवति स्म। तद्वद इहापि भूमेः इत्यस्य विशेषणपदं वर्तते कृष्णोदकपाण्डुसंख्या पूर्वायाः इति। समीचीनं। तर्हि अर्थः कः? अर्थः नाम भूमिशब्दः यः क्वचित् समासे श्रूयते, उत्तरपदत्वेन श्रूयते, अन्तपदत्वेन श्रूयते, तर्हि तस्मात् भूमिशब्दात् पूर्वं यदि एतेषु कश्चन वर्तते, केषु? कृष्णशब्दः, उदक्शब्दः, पाण्डुशब्दः, संख्याशब्दः यदि पूर्वं वर्तते तर्हि एतादृशभूमिशब्दात् अच् इति समासान्तः प्रत्ययः भवति इति उच्यते। इति अर्थः वार्तिकस्य। वार्तिकत्वेन मूले पाठः दृश्यते। व्याख्याता किं कथयति तत् पश्यन्तु। नेदं वार्तिकं नाम इदं वार्तिकं नास्ति, किन्तु अच् प्रत्य इत्यत्र नाम अच् प्रत्यन्ववपूर्वात् सामलोमनः इति यत् सूत्रं वर्तते तत्र अजिति मूल अभियुक्तिः योगविभागमूल अभियुक्तोक्तिः एषा। नाम परन्तु प्रकृते अच् प्रत्यन्ववपूर्वात् सामलोमनः इत्यत्र अच् इति एकं सूत्रं, प्रत्यन्ववपूर्वात् सामलोमनः इति अपरं सूत्रं, सूत्रद्वयमत्र कृतं वर्तते। अत्र योगविभागानन्तरम् एतादृशः अर्थः लभ्यते इति। कः अर्थः? कृष्णोदकपाण्डुसंख्यापूर्व इत्यादि इत्यादि। अतः योगविभागमूल अभियुक्तोक्तिः एषा, नाम कश्चन अभियुक्तः वर्तते, यः एतद्वचनम् उक्तवान् वर्तते, तस्य एषा उक्तिः वर्तते इति कथयति। तत्र तत्त्वबोधिनिकारं यदि पश्यामः, अच् इति योगविभागेन गतार्थमिदम् एवम् उत्तरवार्तिकमपि इति तु तेनापि एतादृशी चर्चा तत्र न कृता वर्तते। अतः अधिकजिज्ञासायै अस्माभिः अत्र भाष्यमेव उद्घाट्य द्रष्टव्यम्। यदि भाष्ये इदं वचनं न स्यात्, किं कृष्णोदकपाण्डुसंख्यापूर्वाया भूमेरजिष्यते क्व अच् प्रत्यन्वव इत्यादिषु, तर्हि तु काशिकायाम् इदं वचनं द्रष्टव्यम्। अतः वयम् अत्रैव स्पष्टतार्थं परिज्ञानाय भाष्यं सद्यः पश्यन्तः स्मः। तत्र एकक्षणस्य समयः भवद्भिः दातव्यः। महाभाष्यं तस्य चतुर्थः भागः अस्ति मम सविधे।
तस्मिन् चतुर्थे भागे वयं पश्यामः सूत्रं ऋक्पूरब्धूः पथामानक्षे इति आदौ व्याख्यातं वर्तते। ततः परं अच् प्रत्यन्वपूर्वात् सामलोम्नः इति सूत्रस्य क्रमः खलु, तत्सूत्रं न व्याख्यातम्। तस्य सूत्रस्य व्याख्यानं न कृतं वर्तते। कस्य? अस्य अच् प्रत्यन्वपूर्वात् सामलोम्नः इति सूत्रं भाष्यकर्त्रा त्यक्तं वर्तते। अतः भाष्ये अयं विचारः नास्ति। तर्हि निश्चयेन काशिकायां स्यात्। अतः काशिका द्रष्टव्या। तत्र पश्यामः किं कथयति अस्मिन् सूत्रे। अस्तु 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 कथयति अच् प्रत्यन्वपूर्वात् सामलोम्नः प्रति काशिकां पठन्नस्मि, शृण्वन्तु। प्रति अनु अव इत्येवं पूर्वात् सामान्ताल् लोमान्तात् च समासान्तात् अच् प्रत्ययो भवति। अस्तु, प्रतिसामम् अनुसामम् अवसामं प्रतिलोमम् अनुलोमम् अवलोमम् इत्यादि सर्वं पठितम्। अग्रे कथयति कृष्णोदक्पाण्डुपूर्वायाः भूमेरच् प्रत्ययः स्मृतः गोदावर्याश्च नद्याश्च संख्याया उत्तरे यदि। ततः साधयति कृष्णभूमः पाण्डुभूमः उदग्भूमः पञ्चनदं पञ्चगोदावरं नदीभिश्च तत्र इत्यादिषु। अस्तु, उदाहरणानि प्रदाय अग्रे कथयति भूमेः अपि संख्यापूर्वायाः अच् प्रत्ययः इष्यते। द्विभूमः प्रासादः त्रिभूमः दशकं सूत्रम् अन्यत्रापि दृश्यते पद्मनाभः ऊर्णनाभः दीर्घरात्रः समरात्रः अरात्रः तदेतत्सर्वम् इह अच् इति योगविभागं कृत्वा साधयन्ति। यस्, काशिकायाम् अयं विचारः अस्ति। एवम् एवम् एते नव्याः नूतनं लेखितुं कुतः समर्थाः? न तथा न, तद् मया विनोदाय उच्यते। सामर्थ्यम् अस्ति नव्यानामपि, परन्तु कौमुद्यां नव्याः सिद्धाः नव्याः निर्मिताः अभूवन् चेत् किं पठित्वा? काशिकां पठित्वा, महाभाष्यानन्तरं काशिकां पठित्वा ततः परं ते सिद्धान्तान् लिखन्ति। अतः काशिकायाः तादृशम् अत्र उद्धरणं स्वीकृत्य भट्टोजिदीक्षितेन वार्तिकत्वेन अत्र पाठः कृतः वर्तते इति अस्ति विशेषः। कुतः? सः तादृशान् प्रयोगान् दृष्टवान् इत्यतः। एवं खलु? किं कथितवान्? तत्र कारिकामेकां कथयति काशिकाकारः, कृष्णोदक्पाण्डुपूर्वायाः भूमेरजिष्यते इति। कैः इष्यते इति तु नाम तदेव व्याकरणस्य व्याख्यातृभिः इष्यते इत्यर्थः। सः अच् पाणिनीव्याकरणे तु न दृश्यते, परन्तु तदेव योगविभागसामर्थ्यादेव साधनीयः इति यद् उक्तं तेन। अत्र नागेशः किं कथयति इति एकवारं किञ्चित् तत्र दृष्टिं कृत्वा आगच्छामः। यद्यपि इदं सूत्रं तेन व्याख्यातं स्यात् वा न वा इति शेखरं दृष्ट्वा एव ज्ञातुं शक्यते। अस्तु, नागेशः अन्वप्तात् सः अचतुर्विचतुर् कृष्णोदकपाण्डु इति संख्यायाः इति च अच् प्रत्यन्भव इत्यत्र अजिति योगविभागसिद्धाभियुक्तोक्तिरिति बोध्यं। संख्याया इत्येतत् नदीभिश्च इति विहितसमास एव इत्याहुः। भाष्ये योगविभागस्य अदर्शनात् तत्र किं कथयति? पृषोदरादित्वेन इदं सिद्धम् इति। भाष्ये योगविभागचर्चा न कृता वर्तते। सत्यम्, अत्र अस्य विचारस्य मूले वर्तते प्राचीनवैयाकरणाः वर्तन्ते।
काशिकाकारेण अयं विषयः स्फुटीकृतः। यद्यपि भाष्ये नास्ति, अन्यत्र नास्ति, परन्तु योगविभागयुक्तिः तत्र आश्रिता वर्तते प्रयोगान् दृष्ट्वा। तर्हि एतेन किं ज्ञायते नाम अस्माभिः क्वचित् साक्षात् भाष्यादिभिः अपि प्रयोगाणां सिद्धिः जायमाना न दृश्यते। प्रकारान्तरेण तत्र भाष्यकारेण एव ये उपायाः अस्माकं कृते पाठिताः वर्तन्ते तान् उपायान् एव आदाय वयं प्रयोगान् दृष्ट्वा, परन्तु शिष्टप्रयोगान् दृष्ट्वा तत्र तेषां सिद्धिं कर्तुं शक्नुमः। इदानीं कृष्णोदकपाण्डुसङ्ख्यापूर्वायाः भूमेर्जिष्यते इति वार्तिकं मत्वा वस्तुतः काशिकायाम् उक्ताः सन्ति ये सिद्धान्ताः तान् सिद्धान्तान् सङ्कलय्य अत्र दीक्षितः उक्तवान्। सम्यगेव कृतं, यतः तादृशः ते प्रामाणिकाः प्रयोगाः दृश्यन्ते, अन्यत्रापि दृश्यमानाः वर्तन्ते। अतः तान् प्रयोगान् आदाय अत्र यथावत् स्वीकृतवान्। यत् स्वीकर्तुं योग्यं तत् निश्चयेन स्वीक्रियते। यदि एतत् सर्वम् एतादृशः प्रयोगाः न दृश्यन्ते स्म तर्हि निश्चयेन एते नव्याः अनुक्षणं काशिकाकारस्य खण्डनमपि कुर्वन्ति। वस्तुतः तथा न कर्तव्यं। खण्डनं प्रत्याख्यानभाषया कर्तुं शक्यते, परन्तु दीक्षितः बहुत्र यत्तु काशिकायाम् उक्तं तत् प्रामादिकं तन्निर्मूलं प्रमादः किं भवता न कृतः वा इति क्वचित् भाष्ये उक्तमपि विकल्पं कथयति वार्तिकेषु। अतः प्रमादः कस्य वा न जायते। अतः भाष्यकारः पाणिनिं विषये एवं सूत्रान् न कथयति, नाम एतद् पाणिनेः प्रमादः तथा न, सः युक्त्या तत्र प्रत्याख्यानं करोति। अतः अस्माभिरपि युक्त्या तत्र तादृशं प्रत्याख्यानं कर्तव्यम् इति। अतः एव केचन प्राचीनाः तत्र कौमुदीकारस्य एतादृशशैल्यां अरुचिमन्तः कदाचित् भवन्ति, सर्वे तु न। परन्तु पश्यन्तु, एतादृशसन्दर्भान् आदाय अस्माभिः इदमपि ज्ञायते, सः काशिकाकाराय सम्माननम् अपि ददाति। तस्य सर्वमपि सिद्धान्तमादाय अत्र वार्तिकत्वेनैव लिखितवान् सः। अस्तु, भवतु कश्चन विषयः यः भवतां पुरतः अत्र विचारितः, एतेन व्याजेन भाष्यादिकमपि तत्र दृष्टम् अभूत्। भवतु नाम वार्तिकस्य व्याख्यानं कुर्वन् विग्रहादिकमपि दर्शयन् अस्ति, अस्माभिः उक्तमेव, परन्तु व्याख्याता अपि अग्रे किं कथयन् अस्ति तत् पश्यामः। नैव व्याख्याता तु उदाहरणानि एव यच्छन् अस्ति, अतः उदाहरणानि एव पश्यामः। कृष्णेति मूले उदाहरणं दत्तमस्य वार्तिकस्य किं कृष्णभूमः इति, एवं खलु कथयति। कृष्णा भूमिः यस्य इति विग्रहः क्रियते। कस्य? कृष्णभूमः। अग्रिमां प्रक्रियां भवन्तः ज्ञातुं शक्नुवन्ति, भवन्तः पठितवन्तः सन्ति। अलौकिकविग्रहः कथं? कृष्णासु भूमिषु। समीचीनं। तत्र ततः प्रातिपदिकसंज्ञा समासः, बहुव्रीहि समासः अनेकमन्यपदार्थे प्रातिपदिकसंज्ञा सुलुक् कृष्णा भूमि इति अवशिष्यते। स्त्रियाः पुंवदभाषपुंसकादनुः इत्यादिना सूत्रेण तत्र पुंवदभावः कृष्ण इति शब्दः कृष्णरूपेण तत्र श्रूयते। पुंवदभावे सति तत्र स्त्रीत्वस्य निवृत्तौ टापः अपि निवृत्तिः। आम्, तर्हि कृष्णभूमि इत्यवस्थायां कृष्णोदकपाण्डुसङ्ख्यापूर्वायाः भूमेर्जिष्यते इति वचनेन अच् प्रत्ययः, अतः कृष्णभूमि मकारोत्तरवर्तीयः इकारः तस्य लोपः। कृष्णभूम कृष्णभूम सुसस्यरुत्तविसर्गे कृष्णभूमः इति प्रयोगः सिद्ध्यति। एवं खलु? एवमेव तत्र अग्रे उदीची भूमिः यस्य उदग्भूमः इति खलु प्रयोगः साधनीयः वर्तते। अत्रापि समानरूपेण रूपसिद्धिः। यथा अस्माभिः कृष्णभूमः इति प्रयोगः साधितः, तद्वदेव उदग्भूमः इत्यपि। उदीची भूमिः यस्य
उदक् शब्दः दिग्विशेषवाचकः भवति इति वयं जानीमः। अतः अत्रापि पूर्वदेवसमासः प्रातिपदिकसंज्ञा सुब्लुक् पुंवदभावः उदक् इति शब्दः विशिष्यते। उदीचि इत्यस्य यदा पुंवदभावः भवति उदक् भूमिः ककारस्य जष्ट्वेन गकारः उदग् भूमि इति आयाति। उदग् भूमि इत्यस्मात् अच् प्रत्ययः उदग् भूमि भत्वात् उदग् भूमि इत्यस्य इकारस्य लोपः। उदग् भूम उदग् भूम सु सस्यऋतुविसर्गे उदग् भूमः इति प्रयोगः सिद्ध्यति बहुव्रीहौ। अग्रे पाण्डुपूर्वस्य उदाहरणं पश्यन्तु। वार्तिके अग्रिमः शब्दः वर्तते पाण्डु। पाण्डुः भूमिः यस्य, पाण्डुः कश्चन वर्णविशेषः। पाण्डुः भूमिः यस्य सः पाण्डुभूमः। अतः अत्रापि पूर्वदेव सर्वापि प्रक्रिया वर्तते, अच् प्रत्ययः भविष्यति, पाण्डुभूमः इति सिद्ध्यति। पाण्डुः इति स्त्रीलिङ्गे अपि व्यवह्रियते, पुल्लिङ्गे अपि व्यवह्रियते। तत्र गुणवचनाभावात् वोतो गुणवचनात् गुणवचनाभावात् वोतो गुणवचनात् विकल्पेन खलु तत्र ऊङ् उक्तः। अतः यस्मिन् पक्षे ऊङ् न भवति तस्मिन् पक्षे उकारान्तत्वमेव पाण्डुः इत्यस्य लभ्यते स्त्रियामपि। अतः तत्सूत्रमपि एकवारं द्रष्टुं शक्यते स्त्रीप्रत्ययप्रकरणस्थम्। अतः तत्र पुंवद्भावानन्तरमपि पाण्डु इत्येव शब्दः लभ्यते। यदि पाण्डु इति शब्दः अत्र स्त्रियाम् अस्माभिः स्वीक्रियमाणः वर्तते उकारान्तः, तर्हि अपि पाण्डुभूमः इति सिद्ध्यति। पाण्डुशब्दादनन्तरं किमुक्तं वार्तिके? सङ्ख्या। सङ्ख्यापूर्वस्यापि भूमेः अच् इति अवशिष्यते, अच् इति इष्यते, एवं खलु। अथ द्वे भूमि यस्य, एवं खलु। सः द्विभूमः। अग्रे तिस्रः भूमयः यस्य सः त्रिभूमः इति। मूले तु एकः एव प्रयोगः दत्तः वर्तते, द्विभूमः इति। द्विभूमः प्रासादः नाम अयं तादृशः प्रासादः वर्तते यस्य प्रासादस्य द्वे भूमी स्तः। अतः तत्रापि अच् इति प्रत्ययः आयाति। एवं रीत्या तत्र वार्तिकस्य इमानि उदाहरणानि उक्तानि। अग्रे कथयन्नस्ति प्रासादः सर्वत्र विशेष्यः। सर्वत्र नाम सर्वेषु उदाहरणेषु प्रासादः इत्येव विशेष्यत्वेन स्वीकृतः वर्तते व्याख्यात्रा। यद्यपि मूले तु एकत्रैव प्रासादः इति विशेषणत्वेन पठितं भवितुमर्हति। कृष्णभूमः प्रासादः, उदग्भूमः प्रासादः, पाण्डुभूमः प्रासादः, अथवा तत्तत्सन्दर्भानुसारं तत्र अन्यदपि विशेषणं वयं तत्र अन्यदपि विशेष्यपदं वयं स्वीकर्तुं शक्नुमः। समीचीनं। एतावता इदं वार्तिकं पठितम्। अग्रे संख्या वार्तिकमस्ति। संख्याया नदी गोदावरीभ्यां च, तदपि इदमपि काशिकायामेव उक्तं। काशिकायाम् एकं श्लोकवार्तिकत्वेन वचनं पठितं, तद् मया पठितमासीत् पूर्वमपि, अधुनापि पठामि। कृष्णोदक्पाण्डुपूर्वायाः भूमेरच् प्रत्ययस्मृतः गोदावर्याश्च नद्याश्च संख्याया उत्तरे यदि। तस्य एव तत्रत्यस्य सिद्धान्तस्य एव अत्र वार्तिकान्तरत्वेन पाठः कृतः दीक्षितेन। अतः संख्याया नदी गोदावरीभ्यां च इति कथयति अग्रे। इदमपि अजिति योगविभागमूलकमेव इति, नाम भाष्ये इदं सूत्रमेव न व्याख्यातं वर्तते, तर्हि कुतः इदं वार्तिकमपि। अतः योगविभागद्वारा एव अस्यापि सिद्धिः ज्ञातव्या इत्यर्थः। पदविभागः कर्तव्यः। संख्यायाः इति पंचमी विभक्तेः एकवचनं। नदी गोदावरीभ्यां, नदी च गोदावरी च, नदी गोदावर्यौ ताभ्यां, नदी गोदावरीभ्यां पंचमी विभक्तेः द्विवचनं भवति। च इति अव्ययपदं भवति। च इत्यनेन ततः अच् प्रत्ययस्य अनुवर्तनम् अत्र अवगन्तव्यं। समीचीनम्।
कुतः कृष्णोदकपाण्डुसङ्ख्याया भूमेरजिष्यते इत्यतः। समीचीनं। वार्तिकस्य अर्थं कथयन्नस्ति व्याख्याता। सङ्ख्यायाः परः यः नदीशब्दः गोदावरीशब्दश्च ताभ्याम् अच् इष्यते इत्यर्थः। समीचीनं। तर्हि उदाहरणं साध्यते। पञ्चनदं पञ्चानां नदीनां समाहारः इति विग्रहः। क्व इदं पठितमासीत् अस्माभिः उदाहरणं भवन्तः स्मरेयुः। अव्ययीभावसमासप्रकरणे तत्र शङ्का अपि जाता आसीत् अस्माकं तत्र समासान्तः प्रत्ययः केन इति चेत् तादृशशङ्कायां जातायां तत्र अस्माभिः अत्र आगत्य इदं वार्तिकमपि दृष्टम् आसीत्, भवन्तः स्मरेयुः। अतः पञ्चानां नदीनां समाहारः तत्र लौकिकविग्रहः। अलौकिकविग्रहः पञ्चन् आं नदी आं नदीभिश्च इत्यनेन समासः अव्ययीभावसमासः भवति खलु। अतः पञ्चन् नदी न लोपः पञ्चनदी इत्यवस्थायां सङ्ख्यायाः नदीगोदावरीभ्यां च इत्यनेन तत्र अच् प्रत्ययः भवति। पञ्चनदी इति भवति। समीचीनं। पञ्चनदी इत्यवस्थायां तत्र पञ्चनदी इत्यस्य भसौन्यकत्वात् तत्र ईकारस्य लोपः भवति। अतः पञ्चनद् पञ्चनदसु पञ्चनदम् इति सिद्ध्यति। सप्तगोदावरम् इति कथयति अग्रे। सप्तानां गोदावरीणां समाहारः। पूर्वदेव समग्रापि प्रक्रिया वर्तते। सप्तन् इति शब्दः भवति अत्र संख्यावाचकः, तस्य नकारस्य लोपः भवति। कथयति नदीभिश्च इति अव्ययीभावः। तदस्माभिः उक्तमेव। अचि यस्येति च इति लोपः उभयत्रापि। सप्तगोदावरी इत्यत्रापि इकारस्य लोपः यस्येति च इत्यनेन तद्वदेव यथा अस्माभिः पञ्चनदी इत्यत्र कृतः इत्यर्थः। अतः सप्तगोदावरं पञ्चनदम् इति अव्ययीभावसमासस्थम् उदाहरणद्वयम् अत्र आगत्य सिद्धम्। समीचीनम्। अग्रे कथयति। योगविभागात् अन्यत्रापि नाम अच् प्रत्यन्वव इति। ततः पूर्वं किम् उक्तवान् व्याख्याता अग्रिमे पृष्ठे? नाव्ययीभावादित्यं। सा प्रक्रिया तु ज्ञायते, भवद्भिः पठितपूर्वा सा प्रक्रिया। नाव्ययीभावाद् अतों तु पञ्चम्या इति नामादेशः क्व पञ्चनदं सप्तगोदावरम् इत्यादिषु। समीचीनं। अग्रे किं कथयति चेत् तत्र काशिकायाम् उक्तं तदेतत् सर्वम् इह अच् इति योगविभागं कृत्वा सिद्ध्यति। तत्र मध्ये उक्तवान् अन्यत्रापि दृश्यते पद्मनाभः ऊर्णनाभः दीर्घरात्रः समरात्रः अरात्रः इति तत्र योगविभागचर्चा काशिकायामपि कृता वर्तते। अतः तं सिद्धान्तमेव अत्र यथावत् स्वीकृत्य दीक्षितः कथयति किं योगविभागात् अन्यत्रापि पद्मनाभः इति। पद्मं नाभौ यस्येति विग्रहः। ततः पूर्वं व्याख्यातरा किमुक्तम् अन्यत्रापि इति शेषः कः अच् इति शेषः नाम अच् दृश्यते अन्यत्रापि भवति इति। अतः पद्मनाभः पद्मं नाभौ यस्येति विग्रहः। अतः अत्र व्यधिकरणं बहुव्रीहिः भवति। पद्मनाभौ इत्यत्र पद्मनाभि इत्यस्मात् अच् इति प्रत्ययः पूर्ववत् प्रक्रिया भत्वात् भकारोत्तरवर्तीयः इकारः अस्ति तस्य लोपः भवति। पद्मनाभ सुसस्य ऋत्वविसर्गे पद्मनाभः इति सिद्ध्यति। अग्रे किं कथयन्नस्ति तत् पश्यन्तु। वस्तुतस्तु
योगविभागस्य भाष्ये अदर्शनात् पृषोदरादित्वम् एव उचितं नागेशस्य अयं सिद्धान्तः नागेशेन प्रतिपादितः वर्तते। नाम योगविभागः भाष्यसूत्रमेव न व्याख्यातं न च अन्यत्र क्वापि योगविभागचर्चा एषा कृता वर्तते। अतः पृषोदरादित्वमेव उचितं। पृषोदरादिगणे एव स्वयमेव तत्र सूत्रकारेण उक्तम् अस्ति पृषोदरादीनि यथोपदिष्टम्। अतः तस्मिन् गणे अस्य अन्तर्भावः कर्तव्यः इति कथयति। इति नागेशमतं पुरस्कृत्य एषः कथयति। तत्र दीक्षितेन तु अत्र न उच्यमानं वर्तते। प्रौढमनोरमायाम् उक्तं स्याद्वा न वा तदर्थं तु प्रौढमनोरमा एव द्रष्टव्या। प्रकृते तु तथा तेन नोक्तं। समीचीनं भवतु। एवं तर्हि एतावता अच्प्रत्यन्ववपूर्वात् सामलोम्नः इति सूत्रगतः विषयः समाप्तः भवति। इदानीं वयम् अग्रिमस्य सूत्रस्य आरम्भं कुर्मः। अग्रिमं सूत्रं भवति अक्ष्णोदर्शनात् इति। अक्ष्णोदर्शनात् इति सूत्रस्य पदच्छेदः द्रष्टव्यः। किं कथयति? अक्ष्णः इति पञ्चमी विभक्तेः एकवचनं भवति प्रथमं पदम्। अदर्शनात् इति अपि पञ्चमी विभक्तेः एकवचनं भवति। तत्र अदर्शनात् इत्यत्र नञ् तत्पुरुषः वर्तते। न दर्शनम् अदर्शनं तस्मात् अदर्शनात्। अच् इत्यस्य अनुवर्तनं भवति। अच् प्रत्यन्वपपूर्वात् सामलोम्नः। ततः समासान्तः इति अनुवर्तते। तद्धिताः इत्यपि अनुवर्तते। ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्यादीनाम् अनुवर्तनं यथावत् ज्ञातव्यम्। समीचीनं। किं कथयति? व्याख्याता तद्द्रष्टव्यम्। अदर्शनादिति छेदः। अक्षणः अदर्शनात् सः अस्माभिः दृष्टः एव। अग्रे कथयति दृश्यते अनेन इति दर्शनं। चक्षुः इत्यर्थः स्वीक्रियमाणः वर्तते। कस्य? चक्षुः इत्यस्य। कर्णे ल्युट् क्व दर्शनम् इत्यत्र। अतः एव दृश्यते अनेन इति खलु विग्रहः कृतः। अतः प्रकृते कर्णे ल्युट् प्रत्ययः भवति। अग्रे कथयति अचक्षुर्वाचिनः इति फलितम्। अचक्षुर्वाचिनः इति आहत्य अर्थः लभ्यते इत्यर्थः। समीचीनं। तदाह अचक्षुः पर्यायादिति। तत्र कथयति मूले सूत्रार्थं पश्यन्तु। अचक्षुपर्यायात् तत्र मूले विसर्गः खलु योजनीयः। अचक्षुपर्यायात् इति कथमुच्यते? एतेन व्याख्यात्रा सम्यक् पाठः कृतः। अचक्षुः पर्यायात् यथा चक्षुस् इति खलु प्रातिपदिकं भवति। अतः मूले सूत्रार्थकरणसमये विसर्गः योजनीयः। सः लेखनदोषः जातः अस्ति। तत्र भवन्तः धैर्यपूर्वकं विसर्गं योजयितुं शक्नुवन्ति खलु। मया सह विसर्गः योजितः भवतु नाम। तर्हि इदानीं सूत्रार्थं पश्यन्तु। अचक्षुः पर्यायात् अक्षणः अच् स्यात्। अच् इति प्रत्ययः स्यात्। स च प्रत्ययः समासान्तः इति।
इति एतावानेव तस्य अर्थः सूत्रस्य वर्तते। किं कथयति व्याख्याता तत् पश्यामः। अक्षिशब्दः तत्सदृशे लाक्षणिकः इति सूचयितुम् इव शब्दः प्रयुज्यते। क्व उदाहरणे गवाक्षम् इवेति। नाम उदाहरणचर्चा क्रियमाणा वर्तते। व्याख्यात्रा गवाक्षम् इवेति ततः कथितवान् अक्षिशब्द, पुनः पठन् अस्मि, अक्षिशब्दः तत्सदृशे लाक्षणिकः। नाम अक्षिशब्दः तत्सदृशः, नाम तत्सदृशः कश्चन अन्यः वर्तते पदार्थः अथवा अन्यद् वस्तु किमपि तत्सदृशं वर्तते अक्षिसदृशं, तदर्थमपि तस्य व्यवहारः क्रियते, लक्षणया क्रियते। लोके वयं तादृशान् असकृतप्रयोगान् कुर्मः। अतः यथा सिंहो माणवकः, माणवकः सिंहः, सः सिंहः तु न भवति, परन्तु सिंहः इव भवति इति। अतः लक्षणया लाक्षणिकाः ते प्रयोगाः भवन्ति। अतः अत्रापि तद्वदेव अक्षिशब्दः तत्सदृशे लाक्षणिकः इति सूचयितुम् इव शब्दः प्रयुज्यते। इव शब्दः यः अस्ति तस्य प्रयोगः क्रियते इत्यर्थः। उदाहरणे कथयति मुख्यवृत्त्या चक्षुर्वाचकत्वाभावात्। मुख्यावृत्तिः यदि अत्र स्वीकृता, अभिधाख्यावृत्तिः यदि स्वीकृता अत्र, नाम मुख्यार्थः एव यदि स्वीकृतः, लाक्षणिकार्थः यदि न स्वीक्रियेत, तर्हि तु चक्षुर्वाचकत्वाभावात्, किं कथयति, मुख्यवृत्त्या चक्षुर्वाचकत्वाभावात् अच्, नाम चक्षुः चक्षुर्वाचकत्वस्य अभावः भवति। नाम चक्षुर्वाचकत्वाभावे सत्यपि अच् प्रत्ययः भवति। क्व गवाक्षः इत्यादिषु। पुंस्त्वं लोकात्, समीचीनं। तर्हि विग्रहः कृतः, गवाम् अक्षीव गवाक्षः। विग्रहः कथं, गो अक्षि, गो आम् अक्षि सु, षष्ठीसमासः खलु। गवाक्षः गवाक्षः, गवाम् अक्षि इव, तथा वा षष्ठीसमासः वा अथवा समासान्तरम् अत्र आश्रयणीयं, परन्तु पूर्वपदं तु षष्ठ्यन्तमेव वर्तते। अतः समासविधानं स्फुटतया नोक्तम्। एकक्षणं टीकान्तरं पश्यामि। टीकान्तरेपि न दृश्यते, परन्तु एवम् इव इति प्रयोगः, नाम एतादृशलाक्षणिकप्रयोगे सति इव इत्यादीनां शब्दानां प्रयोगपूर्वकं षष्ठीसमासपठनवेलायां तु अस्माभिः तादृशः षष्ठीसमासः न पठितः। किञ्च तत्र उपमानानि सामान्यवचनैः इति, तत्रापि उपमानानि सामान्यवचनैः समस्यन्ते। तत्रापि घन इव श्यामः, तत्र पूर्वपदं षष्ठ्यन्तं न भवति। एवञ्च उपमिदं व्याघ्रादिसामान्यप्रयोगे पुरुषः व्याघ्र इव, पुरुषव्याघ्रः, तत्रापि उभयोः पदयोः मध्ये तत्र विभिन्नविभक्तिकः प्रत्ययः न दृष्टः। अतः प्रकृते गवाम् अक्षि इव इति उच्यमानं वर्तते खलु। तर्हि गवाम् इति षष्ठ्यन्तं वर्तते, अतः षष्ठीसमासः वक्तव्यः इति भाति। एवं किल। लक्षणया प्रयोगः साधनीयः। इव इति इत्यस्य तु लक्षणया अत्र अन्तर्भावः इत्येव वक्तव्यं, नास्ति अन्यः उपायः इति मम भाति। भवतु नाम एतादृशसन्दर्भे अपि किञ्चित् स्पष्टतया उच्यते यदि
हाँ लब्धं लब्धं लब्धम् अधः आगच्छन्तु तत्त्वबोधिनीं पश्यन्तु गवाक्ष इति गावः किरणाः अक्षिशब्दः रन्ध्रवाची षष्ठीसमासः आम् उपकृताः वयम् अस्तु संशयः जातः आसीत् तस्य निवारणमभूत् षष्ठीसमासः तत्त्वबोधिनीकारः कथयति युक्तिः अपि सैव अस्ति अन्यथा मार्गः नास्ति बहुत्र नाम कुतः लक्षणया अत्र सिद्धिः जायमाना अस्ति अतः षष्ठ्यन्तं लभ्यते इति कृत्वा षष्ठीसमासः वक्तव्यः इति किमाह अग्रे किं कथयन्नस्ति तर्हि का स्थितिः कस्यां स्थितौ वयम् आस्म गो अक्षि अस्यां स्थितौ स्मः खलु अच् प्रत्ययः गो अक्षि अ गो इति ओकारस्य स्थाने अवादेशः अवङ्स्फोटायनस्य इति गवा अक्षि सवर्णदीर्घः गवाक्षि अ भत्वात् क्षि इत्यत्र विद्यमानस्य इकारस्य लोपः गवाक्ष अ गवाक्ष सु सस्यरुत्तविसर्गे गवाक्षः किमर्थं तर्हि अत्र परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति न क्रियते अक्षिशब्दः नपुंसकलिङ्गे गवाक्षम् इति कुतः न उच्यते इति चेत् कथयति व्याख्याता पुंस्त्वं लोकात् नाम प्रकृते पुंस्त्वं यद् वर्तते तद् लोकात् लोके अपि लोकादपि लिङ्गव्यवस्था स्वीक्रियते सर्वापि लिङ्गव्यवस्था शास्त्रधीना एव न इति यथा लोके तथा व्याकरणे इति क्वचित् सिद्धान्तः अपि स्वीक्रियते न यथा लोके तथा व्याकरणे इत्यपि क्वचित् सिद्धान्तः स्वीक्रियते तर्हि सर्वमपि एतत् सिद्धान्तस्वीकारः अस्वीकारः इत्यादिकं प्रयोगाणां सिद्ध्यर्थम् एव नान्यत् उद्देश्यम् इति एतावान् अस्माकम् अद्यतनः तृतीयः पाठः एषः सर्वसामासान्तप्रकरणस्य सम्पन्नः अवशिष्टान् विचारान् वयम् अग्रिमे पाठे पठिष्यामः अत्रैव अद्यतनमङ्गलं भवति पाठोपसंहारश्च भवति मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च व्याकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः।